श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। एकोनत्रिंशः सर्गः। एकोनत्रिंशः सर्गः। शुभनिमित्तानि। शुभनिमित्तानि। तथागतां तां व्यथितामनिन्दितां। तथागतां तां व्यथितामनिन्दितां। तथागतां तां व्यथितामनिन्दितां। तथागतां तां व्यथितामनिन्दितां। व्यपेतहर्षां परिदीनमानसां। व्यपेतहर्षां परिदीनमानसां। व्यपेतहर्षां परिदीनमानसां। व्यपेतहर्षां परिदीनमानसां। शुभां निमित्तानि शुभानि भेजिरे। शुभां निमित्तानि शुभानि भेजिरे। शुभां निमित्तानि शुभानि भेजिरे। शुभां निमित्तानि शुभानि भेजिरे। नरं श्रिया जुष्टमिवोपजीविनः। नरं श्रिया जुष्टमिवोपजीविनः। नरं श्रिया जुष्टमिवोपजीविनः। नरं श्रिया जुष्टमिवोपजीविनः। तथागतां तां व्यथितामनिन्दितां व्यपेतहर्षां परिदीनमानसां। शुभां निमित्तानि शुभानि भेजिरे। नरं श्रिया जुष्टमिवोपजीविनः। तस्या शुभं वाममरालपक्ष्म। तस्या शुभं वाममरालपक्ष्म। तस्या शुभं वाममरालपक्ष्म। तस्या शुभं वाममरालपक्ष्म। राजीवृतं कृष्णविशालशुक्लं। राजीवृतं कृष्णविशालशुक्लं। राजीवृतं कृष्णविशालशुक्लं। राजीवृतं कृष्णविशालशुक्लं। प्रास्पन्दतैकं नयनं सुकेश्या। प्रास्पन्दतैकं नयनं सुकेश्या। प्रास्पन्दतैकं नयनं सुकेश्या। प्रास्पन्दतैकं नयनं सुकेश्या। मीनाहतं पद्ममिवाभिताम्रम्। मीनाहतं पद्ममिवाभिताम्रम्। मीनाहतं पद्ममिवाभिताम्रम्। मीनाहतं पद्ममिवाभिताम्रम्। तस्या शुभं वाममरालपक्ष्म। राजीवृतं कृष्णविशालशुक्लं। प्रास्पन्दतैकं नयनं सुकेश्या। मीनाहतं पद्ममिवाभिताम्रम्। भुजश्च चार्वञ्चितपीनवृत्तः। भुजश्च चार्वञ्चितपीनवृत्तः। भुजश्च चार्वञ्चितपीनवृत्तः। भुजश्च चार्वञ्चितपीनवृत्तः। परार्ध्यकाला गरुचन्दनार्हः। परार्ध्यकाला गरुचन्दनार्हः। परार्ध्यकाला गरुचन्दनार्हः। परार्ध्यकाला गरुचन्दनार्हः। अनुत्तमेनाध्युषितः प्रियेण। अनुत्तमेनाध्युषितः प्रियेण। अनुत्तमेनाध्युषितः प्रियेण। अनुत्तमेनाध्युषितः प्रियेण। चिरेण वामः समवेपताशु। चिरेण वामः समवेपताशु। चिरेण वामः समवेपताशु। चिरेण वामः समवेपताशु। भुजश्च चार्वञ्चितपीनवृत्तः। परार्ध्यकाला गरुचन्दनार्हः। अनुत्तमेनाध्युषितः प्रियेण। चिरेण वामः समवेपताशु। गजेन्द्रहस्तप्रतिमश्च पीनः। गजेन्द्रहस्तप्रतिमश्च पीनः। गजेन्द्रहस्तप्रतिमश्च पीनः। गजेन्द्रहस्तप्रतिमश्च पीनः। तयोर्द्वयो संहतयो सुजातः। तयोर्द्वयो संहतयो सुजातः। तयोर्द्वयो संहतयो सुजातः। तयोर्द्वयो संहतयो सुजातः। प्रस्पन्दमानः पुररूरुरस्य। प्रस्पन्दमानः पुनरूरुरस्य। प्रस्पन्दमानः पुनरूरुरस्य। प्रस्पन्दमानः पुनरूरुरस्य। रामं पुरस्तास्थितमाचचक्षे। रामं पुरस्तास्थितमाचचक्षे। रामं पुरस्तास्थितमाचचक्षे। रामं पुरस्तास्थितमाचचक्षे। गजेन्द्रहस्तप्रतिमश्च पीनः। तयोर्द्वयो संहतयो सुजातः। प्रस्पन्दमानः पुनरूरुरस्य। रामं पुरस्तास्थितमाचचक्षे। शुभं पुनर्हेम समानवर्णः। शुभं पुनर्हेम समानवर्णः। शुभं पुनर्हेम समानवर्णः। शुभं पुनर्हेम समानवर्णः। ईषद्रजोध्वस्तमिवालमाक्ष्याः। ईषद्रजोध्वस्तमिवामलाक्ष्याः। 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 वासस्थिताया शिखराग्रदत्याः। वासस्थिताया शिखराग्रदत्याः। वासस्थिताया शिखराग्रदत्याः। वासस्थिताया शिखराग्रदत्याः। किञ्चित् परिस्रंसत चारुगात्र्याः। किञ्चित् परिस्रंसत चारुगात्र्याः। किञ्चित् परिस्रंसत चारुगात्र्याः। किञ्चित् परिस्रंसत चारुगात्र्याः। शुभं पुनर्हेम समानवर्णः। ईषद्रजोध्वस्तमिवामलाक्ष्याः। वासस्थिताया शिखराग्रदत्याः। किञ्चित् परिस्रंसत चारुगात्र्याः। एतैर्निमित्तैरपरैश्च शुभ्रूः। एतैर्निमित्तैरपरैश्च शुभ्रूः। एतैर्निमित्तैरपरैश्च शुभ्रूः। एतैर्निमित्तैरपरैश्च शुभ्रूः। सम्बोधिता प्रागपि साधुसिद्धैः। सम्बोधिता प्रागपि साधुसिद्धैः। सम्बोधिता प्रागपि साधुसिद्धैः। सम्बोधिता प्रागपि साधुसिद्धैः। वातातपक्लान्तमिव प्रनष्टम्। वातातपक्लान्तमिव प्रनष्टम्। वातातपक्लान्तमिव प्रनष्टम्। वातातपक्लान्तमिव प्रनष्टम्। वर्षेण बीजं प्रतिसञ्जहर्ष। वर्षेण बीजं प्रतिसञ्जहर्ष। वर्षेण बीजं प्रतिसञ्जहर्ष। वर्षेण बीजं प्रतिसञ्जहर्ष। एतैर्निमित्तैरपरैश्च शुभ्रूः। सम्बोधिता प्रागपि साधुसिद्धैः। वातातपक्लान्तमिव प्रनष्टम्। वर्षेण बीजं प्रतिसञ्जहर्ष। तस्याः पुनर्बिम्बफलाधरोष्ठम्। तस्याः पुनर्बिम्बफलाधरोष्ठम्। तस्याः पुनर्बिम्बफलाधरोष्ठम्। तस्याः पुनर्बिम्बफलाधरोष्ठम्। स्वक्षिभ्रुकेशान्तमरालपक्ष्म। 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 वक्त्रं बभासे स्मितशुक्लदंष्ट्रम्। वक्त्रं बभासे स्मितशुक्लदंष्ट्रम्। वक्त्रं बभासे स्मितशुक्लदंष्ट्रम्। वक्त्रं बभासे स्मितशुक्लदंष्ट्रम्। राहोर्मुखाच्चन्द्र इव प्रमुक्तः। राहोर्मुखाच्चन्द्र इव प्रमुक्तः। राहोर्मुखाच्चन्द्र इव प्रमुक्तः। राहोर्मुखाच्चन्द्र इव प्रमुक्तः। तस्या पुनर्बिम्बफलाधरोष्ठम्। स्वक्षिभ्रुकेशान्तमरालपक्ष्म। वक्त्रं बभासे स्मितशुक्लदंष्ट्रम्। राहोर्मुखाच्चन्द्र इव प्रमुक्तः। सा वीतशोका व्यपनीततन्द्री। सा वीतशोका व्यपनीततन्द्री। सा वीतशोका व्यपनीततन्द्री। सा वीतशोका व्यपनीततन्द्री। शान्तज्वरा हर्षविवृद्धसत्त्वा। शान्तज्वरा हर्षविवृद्धसत्त्वा। शान्तज्वरा हर्षविवृद्धसत्त्वा। शान्तज्वरा हर्षविवृद्धसत्त्वा। अशोभतार्या वदनेन शुक्ले। अशोभतार्या वदनेन शुक्ले। अशोभतार्या वदनेन शुक्ले। अशोभतार्या वदनेन शुक्ले। शीतांशुना रात्रिरिवोदितेन। शीतांशुना रात्रिरिवोदितेन। शीतांशुना रात्रिरिवोदितेन। शीतांशुना रात्रिरिवोदितेन। सा वीतशोका व्यपनीततन्द्री शान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुना रात्रिरिवोदितेन। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे शुभनिमित्तानि नाम एकोनत्रिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।